दातुम् यज्ञाय दातुम् यज्ञपतये दातु दैवी स्वस्तिरस्तु नः स्वस्ते मानुषेभ्यः पूर्वम् जिलादुवेशकम् सन्नो अस्तु द्विपदे शञ्चतुष्पते ॐ शान्ति शान्ति शान्तिः ॐ सहस्रशी पुस्येषा नः यवनेनानिरोहति एतावानस्य महिमा अशोच्यायाधिष्ठपूरुषः पादोऽस्य विश्वा भूतानि कृपादस्यामृतम् दिवि कृपा भूर्वापुदैः पुरुषः पादोऽस्य त्वत् विश्वम् यत्क्रामय शाशनानशने अधि तस्माणचालक विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चात्मो विमथो पुरः यत्पुरुषेण हविषाः देवा कङ्गल वसन्तो अस्याशीराज्यम् ग्रीष्म विद्मः शरद् कविः सप्तास्यासम् परिदयः त्रिः सप्त समितगृताः देवायज्ञम् तन्मानाः अवद्मम् पुरुषम् पशुन् तम् यज्ञम् बलिः श्रीप्रौक्षम्य पुरुषम् गातमद्रतः तेन देवायजन्त साध्यानिषयस्त्री संस्कृतम् पृष राज्यम् पशोनस्तानश्चक्रे वायव्याय आरण्या ग्राम्याश्चये तस्मात् यज्ञा सर्वभूतः ऋषः सामानि यज्ञिरे चण्डाञ्चि यज्ञिरे तस्मात् तस्मात् ऋजुस्तस्मादजायत

ोदनस्य यत् वैश्यः पद्यादु अजायत चन्द्रमो मनसो जातः चक्षोः सूर्योऽजायत मुखादिन्द्रश्चाग्निश्च प्राणात्मायुरजायत नाज्ञा आसीत् वेदाहवेतम् पुरुषम् महान्तम् आदित्यवर्णत्तमश्रुकाळे सर्वाणि रूपाणि विचिद्यधीयः नामानि कृत्वा जिवध्यतास्ते धाता पुरस्ताव्यमुदा जहार शक्रम् च विद्वान् प्रविशस्ततस्सः स्वमेवम् कृत्वा इह भवति पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि कर्माणि प्रथमान्या सन् ते हाकौ मिमानः स चन्ते यत्प्रभूते साध्याः सन्ति देवाः अज्ञः सम्भोचितव्यसा च कृष्णकर्मणः तस्य त्वष्टा परस्तात् समेवम् विद्वानम् च इह भवति नान्यः पङ्क्तात् यथेयनाय प्रशापतिश्च विगर्धे अन्तः अजायमानो बहुधायते तस्य हीना परिजानन्ति योनिन्नि नरीचीनाम् पदमिच्छन्ति वेदसः ग्रे तद्रवन् यस्वैकम् ब्राह्मणो दिव्यात् तस्य देवा असन्मशे वीक्षते लक्ष्मीस्तपन्यो अहो रात्रे पार्श्वे नक्षस्त्राणि रूपम् अश्विनौ जातम् इष्टम् मणिषाण समम् मणिषाण सर्वौ मनिषाण ओम् ©